express my deep felt thanks to my gurus who have trained me. And today I am in front of you. I could able to stand as a school leader because of my lovely teachers, my parents who nurtured and groomed, trained and given me immense pleasure of knowledge. Thank you. I bow down my head, but those are all lovely gurus who are all into my life and transformed me. So small Thanksgiving ceremony, Guru Chanti. पवित्रो वा सर्वावस्थांगतोऽपि वा यस्मरे पुण्डरीकाक्षं सभाव्यान्तरशुचि आवाहनं नारायणं पद्मभवनं वसिष्ठं षष्ठीं च तत्पुत्रपराशरं च व्यासं सुतं गौडपदं महन्तं गोविन्द योगीन्द्र मधास्य शिष्यं श्रीशङ्कराचार्य मधास्य पद्मपादं च हस्ता मदकां च शिष्यं तं त्रोटकं वादिककारमण्याम् अस्मद्गुरुं सन्ततमानतोऽस्मि श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम् शङ्करं शङ्कराचार्यं केशवं बदरायणं सूत्रभातकृतौ वन्दे भगवन्तौ पुनः पुनः यद्वारे निखिलानियम्बपरिषत् सिद्धिं विधाते निशं श्रीमत्श्रीलसुतं जगद्गुरुपदं नत्वात्मकृतं गतः लोकाज्ञानप्रयोध पठनाधूरं श्रीशङ्करं शर्मदं ब्रह्मानन्दसरस्वतीं गुरुपरं ध्यायामि ज्योतिर्मयम् आवाहनम् आसनं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः स्नानं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः वस्त्रं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः चन्दनं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः पुष्पं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः धूपं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः दीपं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः आचमनीयं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः नैवेद्यं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः अक्षितां समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः ताम्बूलं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः श्रीफलं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः आरार्धिक्यं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवामि सहितं नमामि
आरार्तिक्यं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। आचमनं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। पुष्पाञ्जलिं गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्मा तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। श्रीब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं विश्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरसितं सद्गुरुं तं नमामि। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशकलाञ्जया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। पुष्पाञ्जलिं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। जय गुरुदेव।